सर्वेभ्यो नमो नमः। मम नाम श्रीकृष्णः। अहं कनाडा देशे विनिपेग नगरे वसामि। अद्य अहं ऋग्वेदस्य दशममण्डलस्य उल्लेखित अन्तिमसूक्तं वाचयामि। ॐ संगच्छद्वं संवदध्वं संवोमना आंसि जानतां देवाभागं यथा पूर्वे संजानानामुपासते समानो मंत्र समिति समानीं समानं मनः सहचित्तमेषां समानं मंत्रमभिमन्त्र एव समानेन वो हविषा आजुहोमि समानीव आकोतिः समाना हृदयानिवह समानमस्तु वो मनो यथा आव सुसहासति। ओम श्री गुरुभ्यो नमः। हरिः ओम।